श्री गणेश अष्टोत्तर शतनाम स्तोत्रम्। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः। स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः। शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः। कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः। निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः। अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः। कामिनी कामना काम मालिनी केलिलालिधी। अमोघ सिद्धिराधार आधाराधेयवर्जितः। इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कमण्डलुधरः कल्पः कपर्दी कटिसूत्रभृत्। कारुण्यदेह कपिलो गुह्यागमनिरूपितः। गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः। पूर्णानन्दः परानन्दो धनदो धरणीधरः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। भव्यो भूतालयो भोग दाता चैव महामनः। वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः। विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक्। स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः। कीर्तिदः शोकहारी च त्रिवर्गफलदायकः। चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। कामरूपः कामगतिः द्विरदो द्वीपरक्षकः। क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः। प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः। भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः। इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं। सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं। ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः। स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः।
सम्भुतेजायज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः सम्भुतेजायज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान
मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दी-कटिसूत्रभृत् कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दी-कटिसूत्रभृत् कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो
घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दी कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः
कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दी कटिसूत्रभृत् कारुण्यदेह कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः
इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधिः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दी कटिसूत्रभृत् कारुण्यदेह कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो
दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दी कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः
पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम
इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालिधी अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलुधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहकपिलो गुह्यागमनिरूपितः गुहासयोगहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः
भव्यो भूतालयो भोग दाता चैव महामनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुः हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिः द्विरदो द्वीपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतम् अष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नाम् आकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्रह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति।